Chapter 5, Sloka 2. Shri Bhagavan Uvacha. Shri Bhagavan Uvacha. Shri Bhagavan Uvacha. Sannyasa Karma Yogascha. Sannyasa Karma Yogascha. Sannyasa Karma Yogascha. Nishreyasakaravubhau. Nishreyasakaravubhau. निःश्रेयसकरावुभौ श्रीभगवान् उवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ श्रीभगवान् उवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ श्रीभगवान् उवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ श्री भगवान् उवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ श्री भगवान् उवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् तयोस्तु कर्मसन्न्यासात् तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते कर्मयोगो विशिष्यते कर्मयोगो विशिष्यते तयोस्तु कर्मसन्न्यासात् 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 कर्मयोगो विशिष्यते श्री भगवान् उवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.